बन्धुं सखा तमेव तमेव विद्या तरुणं तमेव तमेव सर्वं देव। मङ्गलं भगवान् विष्णु मङ्गलं गरुडाध्वजं मङ्गलं पुनरीकाक्षे मङ्गलाय तनोहरि शान्ति कर्माणि सर्वदा स्वपूजो दर्शनैकरतो महात्मा शृणं मम। या देवी सर्वभूतेषु भ्रान्तिरूपेण सन्तिता नमः तस्मै नमः तस्मै नमः तस्मै नमो नमः। सर्वादिनार्थं परित्रणं परायणं सर्वसार्थ हरे देवी नारायणी नमस्ते। जयत देवी चामुण्डे जयत बुधारिं जय सर्वती देवी कालरात्रि नमस्तुते। शान्तकारं भुजनं पद्मं सुरेशं विश्वधारणं गगनवेगशुभाङ्गलिं लक्ष्मीकान्तं कमलं वन्दे हर्षं। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनो वा प्रतिस्वात् करोमि यज्ञं सकलं तस्मै नारायणाति समनो तुलसीदेवताभ्यो नमः।